ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಓಂ ಅಥ ಶ್ರೀ ಸೂಕ್ತಂ. ಓಂ ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ. ಓಂ ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ. ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ. ಸುವರ್ಣರಜತಸ್ರಜಾಂ. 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 ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ ಸುವರ್ಣರಜತಸ್ರಜಾಂ. ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ ಸುವರ್ಣರಜತಸ್ರಜಾಂ. ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ ಸುವರ್ಣರಜತಸ್ರಜಾಂ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ. ಜಾತವೇದೋ ಮಹಾವಹ. ಜಾತವೇದೋ ಮಹಾವಹ. ಜಾತವೇದೋ ಮಹಾವಹ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಹಾವಹ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಹಾವಹ. ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಹಾವಹ. ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ. ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ. ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ. ಲಕ್ಷ್ಮೀಮನಪಗಾಮಿನೀಂ. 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 ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ ಲಕ್ಷ್ಮೀಮನಪಗಾಮಿನೀಂ. ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ ಲಕ್ಷ್ಮೀಮನಪಗಾಮಿನೀಂ. ತಾಂ ಮಹಾವಹ ಜಾತವೇದೋ ಲಕ್ಷ್ಮೀಮನಪಗಾಮಿನೀಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ. ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ ಗಾಮಶ್ವಂ ಪುರುಷಾನಹಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ. ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನೀಂ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ. ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ. ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಶ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ. ಶ್ರೀರ್ಮಾ ದೇವಿ ಜುಷತಾಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ. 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 ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ. ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ. ಕಾಂಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಂ ಆರ್ದ್ರಾಂಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ.
कांसोऽस्मितां हिरण्यप्राकारामार्द्रान् ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां पद्मे स्थितां पद्मवर्णां पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियं तामिहोपह्वये श्रियं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं चन्द्रां प्रभासां यशसा ज्वलन्तीं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके श्रियं लोके श्रियं लोके देवजुष्टामुदारां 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 चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां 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 तां पद्मिनीमीं शरणमहं प्रपद्ये तां पद्मिनीमीं शरणमहं प्रपद्ये तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे अलक्ष्मीर्मे नश्यतां त्वां वृणे अलक्ष्मीर्मे नश्यतां त्वां वृणे तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो आदित्यवर्णे तपसोऽधिजातो आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः वनस्पतिस्तव वृक्षोऽथ बिल्वः वनस्पतिस्तव वृक्षोऽथ बिल्वः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो तस्य फलानि तपसानुदन्तो तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः मायान्तरायाश्च बाह्या अलक्ष्मीः मायान्तरायाश्च बाह्या अलक्ष्मीः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः उपैतु मां देवसखः उपैतु मां देवसखः कीर्तिश्च मणिना सह कीर्तिश्च मणिना सह कीर्तिश्च मणिना सह उपैतु मां देवसखः कीर्तिश्च मणिना सह उपैतु मां देवसखः कीर्तिश्च मणिना सह उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे कीर्तिमृद्धिं ददातु मे कीर्तिमृद्धिं ददातु मे प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम्
क्षुत्पिपासामलान् ज्येष्ठाम् क्षुत्पिपासामलान् ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अलक्ष्मीं नाशयाम्यहम् अलक्ष्मीं नाशयाम्यहम् क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीं नाशयाम्यहम् क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीं नाशयाम्यहम् क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च अभूतिमसमृद्धिं च अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् सर्वान् निर्नुद मे गृहात् सर्वान् निर्नुद मे गृहात् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुराधर्षाम् गन्धद्वारान् दुराधर्षाम् गन्धद्वारान् दुराधर्षाम् नित्यपुष्टाङ्करीषिणीम् नित्यपुष्टाङ्करेषिणीम् नित्यपुष्टाङ्करेषिणीम् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करेषिणीम् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानाम् ईश्वरीं सर्वभूतानाम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकोतिम् मनसः काममाकोतिम् मनसः काममाकोतिम् वाचः सत्यमशीमहि वाचः सत्यमशीमहि वाचः सत्यमशीमहि मनसः काममाकोतिम् वाचः सत्यमशीमहि मनसः काममाकोतिम् वाचः सत्यमशीमहि मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनां रूपमन्नस्य पशूनां रूपमन्नस्य पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः मयि श्रेश्रयतां यशः मयि श्रेश्रयतां यशः पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः पशूनां रूपमन्नस्य मयि श्रेश्रयतां यशः पशूनां रूपमन्नस्य मयि श्रेश्रयतां यशः कर्दमेन प्रजाभूता कर्दमेन प्रजाभूता कर्दमेन प्रजाभूता मयि सम्भव कर्दमा मयि सम्भव कर्दमा मयि सम्भव कर्दमा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले श्रियं वासय मे कुले श्रियं वासय मे कुले मातरं पद्ममालिनीं मातरं पद्ममालिनीं मातरं पद्ममालिनीं श्रियं वासय मे कुले मातरं पद्ममालिनीं श्रियं वासय मे कुले मातरं पद्ममालिनीं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि आपसृजन्तु स्निग्धानि आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे चिक्लेतवस मे गृहे चिक्लेतवस मे गृहे आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे आपसृजन्तु स्निग्धानि चिक्लेतवस मे गृहे आपसृजन्तु स्निग्धानि चिक्लेतवस मे गृहे निच देवीं मातरम्
निच देवीं मातरम् निच देवीं मातरम् श्रियं वासय मे कुले श्रियं वासय मे कुले श्रियं वासय मे कुले निच देवीं मातरं श्रियं वासय मे कुले निच देवीं मातरं श्रियं वासय मे कुले निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिम् आर्द्रां पुष्करिणीं पुष्टिम् आर्द्रां पुष्करिणीं पुष्टिम् पिङ्गलां पद्ममालिनीं पिङ्गलां पद्ममालिनीं पिङ्गलां पद्ममालिनीम् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो महावः जातवेदो महावः चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिम् आर्द्रां यः करिणीं यष्टिम् आर्द्रां यः करिणीं यष्टिम् सुवर्णां हेममालिनीं सुवर्णां हेममालिनीं सुवर्णां हेममालिनीम् आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीम् आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीम् आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो महावः जातवेदो महावः सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो तां महावः जातवेदो तां महावः जातवेदो लक्ष्मीमनपगामिनीं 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 तां महावः जातवेदो लक्ष्मीमनपगामिनीं तां महावः जातवेदो लक्ष्मीमनपगामिनीं तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं यस्यां हिरण्यं प्रभूतं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् गावो दास्योश्वान् गावो दास्योश्वान् विन्देयं पुरुषानहम् विन्देयं पुरुषानहम् विन्देयं पुरुषानहम् यस्यां हिरण्यं प्रभूतं यस्यां हिरण्यं प्रभूतं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् गावो दास्योश्वान् विन्देयं पुरुषानहम् गावो दास्योश्वान् विन्देयं पुरुषानहम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यशुचिः प्रयतो भूत्वा यश्चुचिः प्रयतो भूत्वा यश्चुचिः प्रयतो भूत्वा जुहुयादाद्यमन्वहम् जुहुयादाज्यमन्वहम् जुहुयादाज्यमन्वहम्
यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चम् च श्रियः पञ्चदशर्चम् च श्रियः पञ्चदशर्चम् च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चम् च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चम् च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चम् च श्रीकामः सततं जपेत् पद्मानने पद्म ऊरो पद्मानने पद्म ऊरो पद्मानने पद्म ऊरो पद्माक्षी पद्मसम्भवे पद्माक्षी पद्मसम्भवे पद्माक्षी पद्मसम्भवे पद्मानने पद्म ऊरो पद्माक्षी पद्मसम्भवे पद्मानने पद्म ऊरो पद्माक्षी पद्मसम्भवे पद्मानने पद्म ऊरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी त्वं मां भजस्व पद्माक्षी त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् येन सौख्यं लभाम्यहम् येन सौख्यं लभाम्यहम् त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी अश्वदायी च गोदायी अश्वदायी च गोदायी धनदायी महाधने धनदायी महाधने धनदायी महाधने अश्वदायी च गोदायी धनदायी महाधने अश्वदायी च गोदायी धनदायी महाधने अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी धनं मे जुषतां देवी धनं मे जुषतां देवी सर्वकामांश्च देहि मे सर्वकामांश्च देहि मे सर्वकामांश्च देहि मे धनं मे जुषतां देवी सर्वकामांश्च देहि मे धनं मे जुषतां देवी सर्वकामांश्च देहि मे धनं मे जुषतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मानने पद्मविपद्मपत्रे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी पद्मप्रिये पद्मदलायताक्षी पद्मप्रिये पद्मदलायताक्षी पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले विश्वप्रिये विष्णुमनोनुकूले विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व त्वत्पादपद्मं मयि सन्निधत्स्व त्वत्पादपद्मं मयि सन्निधत्स्व विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रपौत्रधनं धान्यं पुत्रपौत्रधनं धान्यं पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवेरथं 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 पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवेरथं पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवेरथं पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता प्रजानां भवसि माता प्रजानां भवसि माता आयुष्मन्तं करोतु माम् आयुष्मन्तं करोतु माम् आयुष्मन्तं करोतु माम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम्
प्रजानां भवसि माता आयुष्मन्तं करोतु माम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुः धनमग्निर्धनं वायुः धनमग्निर्धनं वायुः धनं सूर्यो धनं वसुः धनं सूर्यो धनं वसुः धनं सूर्यो धनं वसुः धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिः धनमिन्द्रो बृहस्पतिः धनमिन्द्रो बृहस्पतिः वरुणं धनमश्नुते वरुणं धनमश्नुते वरुणं धनमश्नुते धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिब वैनतेय सोमं पिब वैनतेय सोमं पिब सोमं पिबतु वृत्रः सोमं पिबतु वृत्रः सोमं पिबतु वृत्रः वैनतेय सोमं पिब सोमं पिबतु वृत्रः वैनतेय सोमं पिब सोमं पिबतु वृत्रः वैनतेय सोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनः सोमं धनस्य सोमिनः सोमं धनस्य सोमिनः मह्यं ददातु सोमिनी मह्यं ददातु सोमिनी मह्यं ददातु सोमिनी सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यम् न क्रोधो न च मात्सर्यम् न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः न लोभो न शुभामतिः न लोभो न शुभामतिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भवन्ति कृतपुण्यानां भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा भक्तानां श्रीसूक्तं जपेत् सदा भक्तानां श्रीसूक्तं जपेत् सदा भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरी वर्षन्तु ते विभावरे वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः दिवो अभ्रस्य विद्युतः दिवो अभ्रस्य विद्युतः वर्षन्तु ते विभावरी दिवो अभ्रस्य विद्युतः वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजानि रोहन्तु सर्वबीजानि रोहन्तु सर्वबीजानि अवब्रह्मद्विषो जहि अवब्रह्मद्विषो जहि अवब्रह्मद्विषो जहि रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि या सा पद्मासनस्था या सा पद्मासनस्था या सा पद्मासनस्था विपुलकटितटी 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 पद्मपत्रायताक्षी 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 या सा पद्मासनस्था विपुलकटितटी या सा पद्मासनस्था विपुलकटितटी या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी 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 गम्भीरावर्तनाभिः गम्भीरावर्तनाभिः
गम्भीरावर्तनाभिः स्तनभरनमिता स्तनभरनमिता शुभ्रवस्त्रोत्तरीया शुभ्रवस्त्रोत्तरीया गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैः लक्ष्मीर्दिव्यैर्गजेन्द्रैः मणिगणखचितैः मणिगणखचितैः स्नापिता हेमकुम्भैः स्नापिता हेमकुम्भैः लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता नित्यं सा पद्महस्ता वसतु मम गृहे वसतु मम गृहे सर्वमाङ्गल्ययुक्ता सर्वमाङ्गल्ययुक्ता नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं श्रीरङ्गधामेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्ष लब्धविभव ब्रह्मेन्द्रगङ्गाधरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीः सिद्धलक्ष्मीर्मोक्षलक्ष्मीः जयलक्ष्मी सरस्वती सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा
प्रसन्ना भव सर्वदा श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा वराङ्कुशौ पाशमभीतिमुद्राम् वराङ्कुशौ पाशमभीतिमुद्राम् वराङ्कुशौ पाशमभीतिमुद्राम् करैर्वहन्तीं कमलासनस्थाम् करैर्वहन्तीं कमलासनस्थाम् करैर्वहन्तीं कमलासनस्थाम् वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थाम् वराङ्कुशौ पाशमभीतिमुद्राम् करैर्वहन्तीं कमलासनस्थाम् वराङ्कुशौ पाशमभीतिमुद्राम् करैर्वहन्तीं कमलासनस्थाम् बालार्ककोटिप्रतिभां त्रिनेत्राम् बालार्ककोटिप्रतिभां त्रिनेत्राम् बालार्ककोटिप्रतिभां त्रिनेत्राम् भजेऽहमाद्यां जगदीश्वरीं ताम् भजेऽहमाद्यां जगदीश्वरीं ताम् भजेऽहमाद्यां जगदीश्वरीं ताम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं ताम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं ताम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये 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 शिवे सर्वार्थसाधके शिवे सर्वार्थसाधके शिवे सर्वार्थसाधके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी शरण्ये त्र्यम्बके देवी शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सरसिजनिलये सरोजहस्ते सरसिजनिलये सरोजहस्ते सरसिजनिलये सरोजहस्ते धवलतरांशुक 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 गन्धमाल्यशोभे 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 धवलतरांशुक गन्धमाल्यशोभे धवलतरांशुक गन्धमाल्यशोभे धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे भगवति हरिवल्लभे भगवति हरिवल्लभे मनोज्ञे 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 त्रिभुवनभूतिकरि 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 प्रसीद मह्यं प्रसीद मह्यं प्रसीद मह्यं भगवति हरिवल्लभे मनोज्ञे भगवति हरिवल्लभे मनोज्ञे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं त्रिभुवनभूतिकरि प्रसीद मह्यं त्रिभुवनभूतिकरि प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं विष्णुपत्नीं क्षमां देवीं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां माधवीं माधवप्रियां माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं विष्णोः प्रियसखीं देवीं विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां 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 विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् श्रीर्वर्चस्यमायुष्यम् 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 आरोग्यम् आरोग्यम् आरोग्यम्
अविधात् पवमानम् अविधात् पवमानम् अविधात् पवमानम् महीयते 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 श्रीर्वर्चस्यमायुष्यमारोग्यम् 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 आविधात् पवमानम् आविधात् पवमानम् आविधात् पवमानम् महीयते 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 धनं धान्यं पशुम् धनं धान्यं पशुम् धनं धान्यं पशुम् बहुपुत्रलाभम् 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 शतसंवत्सरं दीर्घमायुः शतसंवत्सरं दीर्घमायुः शतसंवत्सरं दीर्घमायुः धनं धान्यं पशुं बहुपुत्रलाभम् धनं धान्यं पशुं बहुपुत्रलाभम् धनं धान्यं पशुं बहुपुत्रलाभम् शतसंवत्सरं दीर्घमायुः शतसंवत्सरं दीर्घमायुः शतसंवत्सरं दीर्घमायुः ऋणरोगारिदारिद्र्य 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 पापक्षुदपमृत्यवः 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 ऋणरोगारिदारिद्र्यपापक्षुदपमृत्यवः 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 भयशोकमनस्तापाः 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 नश्यन्तु मम सर्वदा नश्यन्तु मम सर्वदा नश्यन्तु मम सर्वदा भयशोकमनस्तापा नश्यन्तु मम सर्वदा भयशोकमनस्तापा नश्यन्तु मम सर्वदा भयशोकमनस्तापा नश्यन्तु मम सर्वदा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात्